अथैकसप्ततितमः सर्गः। एवम् ब्रुवाणम् जनकः प्रत्युवाच कृताञ्जलिः। श्रोतुमर्हसि भद्रन्ते कुलम् नः परिकीर्तितम्। प्रदाने हि मुनिश्रेष्ठ कुलम् निरवशेषतः। वक्तव्यम् कुलजातेन तन्निबोध महामते। राजा भूत्रिषु लोकेषु विश्रुतस्वेन कर्मणा। निमिः परमधर्मात्मा सर्वसत्त्ववताम् वरः। तस्य पुत्रो मिथिर्नाम जनको मिथिपुत्रकः। प्रथमो जनको राजा जनकादप्युदावसुः। उदावसोऽस्तु धर्मात्मा जातो वै नन्दिवर्धनः। नन्दिवर्धसुतः शूरः सुकेतुर्नाम नामतः। सुकेतोरपि धर्मात्मा देवरातो महाबलः। देवरातस्य राजर्षेर्बृहद्रथ इति स्मृतः। बृहद्रथस्य शूरो भून्महावीरः प्रतापवान्। महावीरस्य धृतिमान् सुधृतिः सत्यविक्रमः। सुधृतेरपि धर्मात्मा धृष्टकेतुः सुधार्मिकः। धृष्टकेतोश्च राजर्षेर्हर्यश्व इति विश्रुतः। हर्यश्वस्य मरुः पुत्रो मरोः पुत्रः प्रतीन्धकः। प्रतीन्धकस्य धर्मात्मा राजा कीर्तिरथः सुतः। पुत्रः कीर्तिरथस्यापि देवमीढ इति स्मृतः। देवमीढस्य विबुधो विबुधस्य महीध्रकः। महीध्रकसुतो राजा कीर्तिरातो महाबलः। कीर्तिरातस्य राजर्षेर्महारोमा व्यजायत। महारोम्नस्तु धर्मात्मा स्वर्णरोमा व्यजायत। स्वर्णरोम्नस्तु राजर्षेर्ह्रस्वरोमा व्यजायत। तस्य पुत्रद्वयम् राज्ञो धर्मज्ञस्य महात्मनः। ज्येष्ठोऽहमनुजो भ्राता मम वीरः कुशध्वजः। माम् तु ज्येष्ठम् पिता राज्ये सोऽभिषिच्य पिता मम। कुशध्वजम् समावेश्य भारम् मयि वनम् गतः। वृद्धे पितरि स्वर्याते धर्मेण धुरमावहम्। भ्रातरम् देव सङ्काशम् स्नेहात् पश्यन् कुशध्वजम्। कस्यचित्वथ कालस्य साङ्काश्यादागतः पुरात्। सुधन्वा वीर्यवान् राजा मिथिलामवरोधकः। स च मे प्रेषयामास शैवम् धनुरनुत्तमम्। सीता च कन्या पद्माक्षी मह्यम् वैदीयतामिति। तस्या प्रदानान् महर्षे युद्धमासीन्मया सह। सहतोऽभिमुखो राजा सुधन्वा तु मया रणे। निहत्य तम् मुनिश्रेष्ठ सुधन्वानम् नराधिपम्। साङ्काश्ये भ्रातरम् शूरमभ्यषिञ्चम् कुशध्वजम्। कनीयानेष मे भ्राता अहम् ज्येष्ठो महामुने। ददामि परमप्रीतो वध्वौ ते मुनिपुङ्गवा। सीताम् रामाय भद्रन्ते ऊर्मिलाम् लक्ष्मणाय वै। वीर्यशुल्काम् मम सुताम् सीताम् सुरसुतोपमाम्। द्वितीयामूर्मिलाम् चैव त्रिर्वदामि न संशयः। ददामि परमप्रीतो वध्वौ ते मुनिपुङ्गवा। रामलक्ष्मणयो राजन् गोदानम् कारयस्वः। पितृकार्यम् च भद्रन्ते ततो वैवाहिकम् कुरु। मघाह्यद्य महाबाहो तृतीयदिवसे प्रभो। फल्गुन्यामुत्तरे राजंस्तस्मिन् वैवाहिकम् कुरु। रामलक्ष्मणयोरर्थे दानम् कार्यम् सुखोदयम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 170तमः सर्गः।